ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। हरिः ॐ इखे त्वा ऊर्जे त्वा वायवः स्थो देवः वः सविता प्रोऽर्पयतु श्रेष्ठतमायेति श्रेष्ठतमाय कर्मणे आप्यायध्वम् अग्न्याः इन्द्राय भागम् प्रजावतीरिति प्रजावतीः अनमीवाः अयक्ष्माः मा वः स्तेनः ईशत मा अघशग्गोस इत्यघशग्गोसः ध्रुवाः अस्मिन् गोपताविति गोपतौ स्यात् बभ्रेः यजमानस्य पशून् पाहि वसोः पवित्रम् असेद्योः पृथिवी मातर्श्वनः घर्मः विश्वधा इति विश्वधाः परमेण धाम्ना दृग्गोहस्व मा भाः मा ते यज्ञपतिरिति यज्ञपतिः भारिखीत शतधारमिति शतधारम् सहस्रधारमिति सहस्रधारम् देवाः त्वा सविता पुनातु वसोः पवित्रेण शतधारेणेति शतधारेण सुप्वेति सुप्वा काम् अदुक्षः सा विश्वायुरिति विश्व आयुः विश्वकर्मेति विश्वकर्मा विश्वधाया इति विश्वधायाः इन्द्रस्य त्वा भागम् सोमेन आ तनच्मि विष्णो इति विष्णो हव्यम् रक्ष अग्ने व्रतपत इति व्रतपते व्रतम् चरिष्यामि तत् शकेयम् तत् मे राध्यताम् इदम् अहम् अनृतात् सत्यम् उपएमि कः त्वा जुनक्ति सः कस्मै तस्मै कर्मणे वम् वेखाय वम् प्रत्युष्टमिति प्रतिउष्टम् रक्षः प्रत्युष्टा इति प्रतिउष्टाः अरातयः निष्तप्तम् निस्तप्तमिति निस्तप्तम् रक्षः निष्तप्ताः निस्तप्ता इति निस्तप्ताः अरातयः उरु अन्तरिक्षम् अनु एमि धूः असि धुर्व धुर्वन्तम् धुर्वतम् जह अस्मन् धूः असि धुर्व धुर्वन्तम् धुर्वतम् जह अस्मन् धुर्वति तम् धुर्वजम् वयम् धुर्वामः देवानाम् असि वह्नितममिति वह्नितमम् सस्नितममिति सस्नितमम् पप्रीतममिति पप्रीतमम् जुष्टतममिति जुष्टतमम् देवहूतममिति देवहूतमम् अर्घुतम् असि हविर्धानमिति हविः धानम् विष्णुः त्वा क्रमताम् उरु वाताय अपहतमित्यपहतम् रक्षः यच्छन्ताम् पञ्च देवस्य त्वा सवितुः प्रसव इति प्रसवे अश्विनोः बाहुभ्यामिति बाहुभ्याम् पूष्णः हस्ताभ्याम् अग्नये दृष्टम् गृह्णामि अग्निहोमाभ्याम् दृष्टम् गृह्णामि भूताय
त्वा न अरातये स्वाहा अभिविखेखमित्यभिविखेखम् दृग्गोहन्ताम् दुर्जाः पृथिव्याम् उरु अन्तरिक्षम् अनु एमि पृथिव्याः त्वा नाभौ साधयामि अदित्याः उपस्थ इत्युपस्थे अग्ने हव्यम् रक्ष पवित्रे इति पवित्रे स्थाः वैष्णव्यौ सवितुः वः प्रसव इति प्रसवे उत पुनामि अच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिरिति रश्मिभिः देवीः आपः अग्रे गुव इत्यग्रे गुवः अग्रे पुव इत्यग्रे पुवः अग्रे इमम् अद्य यज्ञम् आनयत अग्रे यज्ञपतिमिति यज्ञपतिम् देवयुवमिति देवयुवम् जुह्माः इन्द्रः अवृणीत वृत्रतुर्ज इति वृत्रतुर्जे जोयम् इन्द्रम् अवृणीध्वम् वृत्रतुर्ज इति वृत्रतुर्जे प्रोक्षिता इति प्रोक्षिताः स्थ अग्नये त्वा दुष्टम् प्रोक्षामि अग्निहोमाभ्याम् दैव्याय कर्मणि शुन्धध्वम् देवयज्ञाय इति देवयज्ञाये जत वः अशुद्धाः पराजग्नोरिति पराजग्नोः इदम् वः तत शुन्धामि शर्म असि अवधूतमित्यवधूतम् रक्षः अवधूता इत्यवधूताः अरातयाः अदित्याः त्वक असि प्रतीत्वा अदितिः वेत्तु अद्रेः असि वानस्पत्याः ग्रावा असि पृथु बुध्न इति पृथु बुध्नः प्रतीत्वा अदित्याः त्वक वेत्तु अग्नेः तनोः असि वाचः विसर्जनमिति विसर्जनम् देववीतय इति देववीतये त्वा गृह्णामि बृहग्रावेति बृहत्ग्रावा असि वानस्पत्याः सह इदम् देवेभ्यः हविः शमिक्व शमिक्वेति शमिक्व सुशमीति सुक्षमि शमिक्व शमिक्वेति शमिक्व हविकृत हविः कृदिति हविः कृत आ इः कुक्कुटः असि मधुजिह्व इति मधुजिह्वः इखम् ऊर्जम् आ वद त्वया वयम् सङ्घातगो सङ्घातमिति सङ्घातम् सङ्घातम् जेक्म वरेखवृद्धमिति वरेखवृद्धम् असि प्रतीत्वा वरेखवृद्धमिति वरेखवृद्धम् वेत्तु वेत्तु परापूत वेत्तु परापूतमिति परापूतम् असि प्रतीत्वा वरेखवृद्धमिति वरेखवृद्धम् वेत्तु परापूतमिति परापूतम् रक्षः परापूता इति परापूताः अरातयः अपहतमित्यपहतम् रक्षः वायुः वः विनक्तु देवः वः सविता हिरण्यपानिरिति हिरण्यपानिः प्रतिगृह्णातु अच्छिद्रेण पानिना दृष्टिः असि अप अग्ने अग्निम् आमादमित्यामदम् जहेनिः क्रव्यादमिति क्रव्य अदम् सेध आ देवयजमिति देवयजम् वह ध्रुवम् असि पृथिवीम् भृगोः ब्रह्मवनीति ब्रह्मवनि त्वा क्षत्रवनीति क्षत्रवनि
सजातवनीति सजातवनि उपदधामि भ्रातृव्यस्य वधाय अग्ने ब्रह्मग्निक्व धरुणम् अन्तरिक्षम् धर्त्रम् दिवम् विश्वाभ्यः त्वा आशाभ्यः उपदधामि चितः स्थ ऊर्ध्वचित इत्यूर्ध्वचितः भृगूनाम् अङ्गिरसम् तपसा तप्यध्वम् जिघना असि पर्वती प्रतीत्वा अदित्याः त्वकभित्तु दिवः स्कम्भनीः असि जिघना असि पार्वतीः प्रतीत्वा पर्वतीभित्तु धान्यम् असि जिनुहि देवान् प्राणाय त्वा उदानायेत्युत आनाय व्यानायेति वि आनाय दीर्घम् अनु प्रसितिमिति प्रसितिम् आयुखे धम्म चक्षुखे त्वा महीनाम् पयः असि सम्वपामि आपः ओखदेभिः ओखदयः रसेन रेवतीः जगतीभिः पृच्छन्ताम् मधुमतीरिति मधुमतीः मधुमतीभिरिति मधुमतीभिः पृच्छन्ताम् जनयत्येत्वा सम्मजौमि इदम् अग्नेः इदम् अग्निहोमयोः इखे त्वा घर्मः असि विश्वायुरिति विश्व आयुः उरुप्रथा इत्युरुप्रथाः उरु प्रथस्व उरु ते यज्ञपतिरिति यज्ञपतिः प्रथताम् अग्निः ते त्वचम् मा हिग्गोषीत देवाः त्वा सविता श्रपयतु वरिखिष्टे अधीनाके मा भेः मा सम्मविक्ताः अतमेरुः जज्ञः अतमेरुः जजमानस्य प्रजेति प्रजा भूयात् त्रिताय वा द्विताय एकताय आ ददे अध्वरकृतमित्यध्वरकृतम् देवेभ्यः इन्द्रस्य बाहुः असि दक्षिणः सहस्रवृष्टिरिति सहस्रवृष्टिः शततेजा इति शततेजाः वायुः असि दिग्मतेजा इति दिग्मतेजाः विखतः वधः पृथिवी देवयजनीति देवयजनी ओखद्याः ते मूलम् मा हिग्गोशिखम् व्रजम् गच्छ गोष्ठानम् गोस्थानमिति गोस्थानम् वरिखतु ते द्यौः बधान देव सवितरिति सवितः परमस्याम् पृथिव्याम् शतेन पाशैः जः अस्मान् द्वेष्टि जम् च वयम् दिग्मः तम् अतः मा मौक अप अररुम् पृथिव्यै देवयजनदिति देवयजनादिति देवयजनात् वध्यासम् अररो इत्यररो दिवम् मा कप्तः द्रप्सः ते द्यम् मा स्कन्न गायत्रेण त्वा छन्दसा परिगृह्णामि त्रैष्टुभेन त्रैष्टुभेनेति त्रैष्टुभेन जागतेन सूक्ष्मा च असि शिवा च असि स्योना सुखदा सुसदेति सुसदा ऊर्जस्वती ओजस्वती पुरा क्रूरस्य विश्रेप इति विश्रेपः विरक्षिन्निति विरक्षिन्न उदादायेत्युत आदाय पृथिवीम् जीवदानुमिति जीवदानुम् जम् ऐरयन् चन्द्रमसि स्वधाभिः तम् ऊ इत्यो
धीरासः अनुदिश्येत्यनुदिश्य जजन्ते प्रोक्षणीरिति उक्षणीः ता सादय विखतः वधः असि अनिशित इत्यनिशितः असि सपत्नक्षिदिति सपत्नक्षित वाजिनम् त्वा वाजेध्याया इति वाज इध्याये सम्मार्गे अनिशितेत्यनिशिता असि सपत्नक्षिदिति सपत्नक्षित वाजिनीम् त्वा वाजेध्याया इति वाज इध्याये सम्मार्गे अदित्ये रास्ना असि विष्णोः वेक्पः असि ऊर्जे त्वा तदब्धेन त्वा चक्षुषा तव पश्यामि अग्नेः जिह्वा असि सुहोरिति सुहुः देवेभ्यः धाम्ने धाम्न इति धाम्ने धाम्ने मे भव जजुखे यजुख इति यजुखे जजुखे सवितुः त्वा तेजः असि शुक्रम् अमृतम् धाम नाम प्रियम् देवानाम् अनादृष्टम् देवयजनमिति देवयजनम् असि हरिः ॐ कृष्णः असि श्रीवेदपुरुषार्पणमस्तु।